संस्कृतभाषायाः अध्ययनं कर्तव्यम्। अस्याः एका शैली वर्तते। अनया शैल्या संस्कृतभाषाव्यवहारः कर्तव्यः। तत्र बहवः किं कुर्वन्ति, भाषान्तरसंस्कारबलेन भाषान्तरे तत्तद्वाक्यानि यथा प्रयुज्यन्ते तथा प्रयुञ्जते, बहून् शब्दान् तथा प्रयुञ्जते। संस्कृतभाषाम् अधीत्यापि संस्कृतभाषाशब्दानेव प्रयुञ्जते बहवः, परन्तु प्रयोगशैलिस्तु भाषान्तरे दृष्टा या शैली सा भवति। तथा बहुत्र व्यवहारः, बहुषु जनेषु एतादृशः व्यवहारः अस्माभिः दृष्टः। परन्तु भाषापि शिक्षयितव्या, तत्र भाषाशब्दाः अपि अध्येतव्याः। एवं भाषायाः काचित् शैली वर्तते, तया शैल्या संस्कृतभाषाव्यवहारः कर्तव्यः। तत्र भाषान्तरेषु इत्युक्ते तत्र अर्थस्तु प्रतिपादनीयः अर्थः एक एव भवति, परन्तु प्रतिपादनार्थं या शैली तत्तद्भाषासु भवति ताम् अनुसृत्य वाक्यप्रयोगः अस्माभिः कर्तव्यः भवति। तत्र संस्कृतभाषायाः काचित् शैली वर्तते, प्रयोगे कश्चन प्रकारः अस्ति, सः प्रकारः अवश्यं ज्ञातव्यः। तत्र केचन एवं कुर्वन्ति, तत्र कांश्चन शब्दान् जानन्ति, अनन्तरम् इत्युक्ते भाषान्तरशैल्या संस्कृतभाषाशब्दानां प्रयोगः कदाचित् अध्ययनकाले शोभेत, अध्ययन अनन्तरं तु एतादृशरीत्या प्रयोगः नैव शोभते। संस्कृतभाषायाः या शैली वर्तते इत्युक्ते यदि भाषान्तरशैल्या संस्कृतभाषाप्रयोगः क्रियते तर्हि संस्कृतज्ञानां तच्छ्रवणे किञ्चित् अस्वारस्यं भवति मनसि। तत्र कुतः एवं कथमेवम् अनेन उच्यते, एवम् उच्यते खलु अनेन इति तत्र मनसि अस्वारस्यं भवति। अतः अस्याः भाषायाः या शैली वर्तते सापि अस्माभिः शिक्षयितव्या। तत्र एकम् उदाहरणं वक्तुमिच्छामि। तत्र केनचित् इदम् एकं वाक्यमेव, तत्र किमुक्तमस्ति, मम संस्कृतभाषा नागच्छति इति केनचित् प्रयोगः कृतः। इत्युक्ते अहं संस्कृतं न जानामि इति वक्तव्यम्। नागच्छति इति अयमर्थः, यद्यपि आगच्छति नागच्छति इत्ययं संस्कृतशब्दः एव, मम संस्कृतभाषा नागच्छति इति संस्कृतवाक्यमेव तत्, परन्तु अत्र प्रयोगप्रकारस्तु भाषान्तरीयः अस्ति। भाषान्तरे एतदर्थकः धातुः प्रयुज्यते, आगमनार्थकः धातुः भाषान्तरे प्रयुज्यते। संस्कृतभाषायां तु अस्य धातोः प्रयोगः नैव शोभते संस्कृतभाषायाम्। अतः अत्र धात्वन्तरमेव, नाम प्रकारान्तरेण एव प्रयोगः कर्तव्यः। अहं संस्कृतं न जानामि अथवा अहं संस्कृतं जानामि इति वक्तव्यम्। कैश्चित् किमुच्यते, मम संस्कृतम् आगच्छति, भाषान्तरे एवं प्रयोगः भवति, मम संस्कृतम् आगच्छति, मम संस्कृतं नागच्छति, आगच्छति नागच्छति इति तथा प्रयोगः संस्कृतभाषायां न क्रियते। एवमेव तत्र व्याघ्रस्य वृक्षारोहणं नागच्छति इति एवं प्रयोगः क्रियते, भाषान्तरे तथा प्रयोगः क्रियते। ಹುಲಿಗೆ ಮರ ಹತ್ತಲಿಕ್ಕೆ ಬರುವುದಿಲ್ಲ इति भाषान्तरे तथा प्रयोगः। तत्र व्याघ्रस्य वृक्षमारोढुं नागच्छति इति एवं प्रयोगः कृतः। व्याघ्रस्य वृक्षमारोढुं नागच्छति, व्याघ्रಕ್ಕೆ ಮರ ಹತ್ತಲಿಕ್ಕೆ ಬರುವುದಿಲ್ಲ, ಆರೋಢುಂ ಹತ್ತುವುದಕ್ಕೆ ಬರುವುದಿಲ್ಲ, ನಾಗच्छति इति एतादृशः प्रयोगः भाषान्तरे शोभते, परन्तु संस्कृतभाषायाम् अनेन प्रकारेण प्रयोगः न कर्तव्यः। तत्र किं वक्तव्यं, व्याघ्रः वृक्षमारोढुं न शक्नोति इत्येवं। स व्याघ्रो वा भवतु अन्यः कोऽपि भवतु, व्याघ्रः आरोहति वा न वा तदन्यत्, व्याघ्रो वा भवतु यत्किञ्चिदपि भवतु, यः कोऽपि भवतु, प्रयोगविषये मया उच्यते। प्रयोगप्रकारः कथम् आश्रयितव्यः, कथम् अवगन्तव्यः अस्माभिः इत्यस्मिन् विषये मया उच्यते। अतः संस्कृतभाषायाः काचित् शैली वर्तते, तयैव प्रयोगः कर्तव्यः इत्यपि अस्मिन् विषये सर्वैरपि अवहितैर्भाव्यम्। इत्युक्ते यद्यपि अध्ययनकाले कदाचित् एतादृशानि वाक्यानि अध्येतृमुखात् निस्सरेयुः अध्ययनकाले, परन्तु अध्ययन अनन्तरमपि इत्युक्ते मया इदं विशेषतः कुतः उच्यते इत्युक्ते, तत्र लोके बहवः अस्माभिः संस्कृताध्ययनं कृतम् इति वदन्ति, परन्तु तेषां वाक्यप्रयोगस्तु एतादृशः दृश्यते।
यदा तैः लेखनादिकं वा तत्र भाषणादिकं वा क्रियते तदानीं तेषां शैली प्रकारस्तु वाक्यप्रयोगप्रकारस्तु भाषान्तरसंस्कारानुसारी दृश्यते। अतः तथा मा भूत्, अस्याः यत् वैशिष्ट्यमस्ति तथैव तदनुसृत्यैव अस्याः भाषायाः शब्दाः प्रयोक्तव्याः इत्यस्मिन् विषयेपि सर्वैरपि अवहितैर्भाव्यम्।